योग आत्मा महः पुच्छं प्रतिष्ठा तदप्येष श्लोको भवति विज्ञाने यज्ञं तनुते कर्माणि तनुतेऽपि च विज्ञानं देवाः सर्वे आनन्द आत्मा ब्रह्मपुत्र सन्तमेनं ततो विदुरिति तस्यैष एव शारीर आत्मा यः पूर्वस्य अथातो सुप्रश्नाः उदा विद्वान् लोकं प्रेत्य कश्चन गच्छति विज्ञानं च सत्यं च अनन्तं च सत्यमभवत् अडिगं किं च तत्सत्यमित्याचक्षते तदप्येष श्लोको भवति असद्वा इदमग्र आसीत् ततो वै सदजायत तदात्मानग्र स्वयमकुरुत तस्मात् तत्सुगतमुच्यत इति यद्वै तत्सुगतं रसो वै सः रसगृह्येवायल्लब्धानन्दे भवति तो ह्येवान्नात् प्राण्यात् यदेष आकाश प्रतिष्ठां विन्दते अथ स भयङ्गतो भवति यदह्येवैष एतस्मिन्नन्तरं कुरुते अथ तस्य भयं भवति तत्त्वे भयं विरुषामन्वान स्यात् तदप्येष श्लोको भवति हीशास्मात् बाणः पतते हीशोदेति सूर्यः हीशास्मादेव खल्विमानि भूतानि जायन्ते अन्नेन जातानि जीवन्ति अन्नं प्रयच्छभिसंविशन्ति तद्विज्ञाय पुनरेव वर्णं पितरमुपससार तपो ब्रह्मेति सतपो तप्ते प्राणेन जातानि जीवन्ति प्राणं प्रयच्छभिसंविशन्तीति तद्विज्ञाय पुनरेव वर्णं पितरमुपससार अधीहि भगवो ब्रह्मेति तगुंहावाच तपसा ब्रह्मविदिक्तनो ब्रह्मेति व्यदात् मनसोऽप्येव खल्विमानि भूतानि जायन्ते मनसा जातानि जीवन्ति तद्विज्ञाय पुनरेव वर्णं पितरमुपससार अधीहि भगवो ब्रह्मेति तपसा ब्रह्म विजिज्ञापस्व तपो ब्रह्मेति मनसा खल्विमानि भूतानि जायन्ते तपसा ब्रह्म विजिज्ञापस्व तपो ब्रह्मेति सतपो तप्यत सतपस्तत्त्वा विज्ञानं ब्रह्मेति व्यजानात् विज्ञानात्येव खल्विमानि भगवो ब्रह्मेति सतपो तपसा ब्रह्मेति सतपो तप्यत सतपस्तत्त्वा आनन्दो ब्रह्मेति व्यजानात् परमेभ्यो एवं वेदं प्रतिष्ठते अन्नपानं आदो भवति ఇది ఒక మంత్రానికి సంబంధించినటువంటిది అన్నం తనింద్యాత్ తద్గతం ప్రాణో వా అన్నం శరీరం ఆదం ప్రాణే శరీరం ప్రాణ ప్రతిష్ఠితః తదేతదన్న అన్నే प्रतिष्ठितं वेदप्रतिष्ठितन्नमन्ये प्रतिष्ठितं वेद प्रतिष्ठते भवति महान् भवति प्रजया वसवे ब्रह्मवत्नं बहुकुर्वीन्नारामन्ये प्रतिष्ठितं स एतदन्नमन्ये प्रतिष्ठितति प्रतिष्ठितं अन्नवा भवति ब्रह्मवर्चसेन महान् कीर्त्यान्नगुं राद्धं मध्यगास्मान्नगुं राद्धते कर्मेति हस्तयोः गतेति पादयोः विमुक्तिर्षीः कृत्तु वामिति विद्युति यश इति पशुषु ज्योतिरिति नक्षत्रेषु प्रजातिरमृतमानन्द इत्युपस्थे सर्वमित्याकाशे तत्प्रतिष्ठेत्युपासीत प्रतिष्ठावान् भवति एतं मनोमयमात्मानुपसङ्क्रम्य एतं विज्ञानमयमात्मानुपसङ्क्रम्य एतमानन्दमयम्
बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो तमेव प्रत्यक्षं ब्रह्मासि प्रत्यक्षं ब्रह्म वदिष्यामि अवतु माम् अवतु भगवान् तिष्ठान् शन्नो शन्नो विष्णुरुक्रमो ब्रह्मणे नमस्ते संहिताय उपनिषदं व्याः पञ्चस्वधिकरणे ज्योतिषमधिविद्यमधिपदमध्यात्मा इत्याचक्षते वायुः सन्धानम् इत्यभिलोकम् अथाधिज्योतिः पूर्वरूपम् आपः सन्धिः इत्यधि आचार्यः पूर्वरूपम् विद्यासन्धिः इत्यधिविद्यम् अथा जननगुं सन्धानम् अथराहणरूपम् वाक्सन्धिः इत्यध्यात्मम् एवमानसामशभो विश्वरूपः छन्दोभ्योऽध्यमतात् सम्बभूव समेन्द्रो मेधया स्पृणोतु मम तस्य देवधारणो भूयासम् शरीरं मे विदर्शनम् जिह्वा मे मधुमत्तमा कर्णाभ्याश्रवम् ब्रह्मणः कोशो मेधया विहितः श्रुतं मे गोपाभिधन्वाना पूर्वाणा क्षीरमात्मनः मासागुं शिवमकावश्च अन्नपानेन सर्वदा ततो मे श्रियमावः लोमशां पशुभिः सह स्वाहा आमायन्तु ब्रह्मचारिणः स्वाहा स्वाहा यमायन्तु ब्रह्मचारिणः स्वाहा क्षमायन्तु ब्रह्मचारिणः स्वाहा यानवस्य सोऽसानः स्वाहा तन्त्वा भगप्रविशानः स्वाहा समाभगप्रविश स्वाहा तस्मिन् सहस्रशाखे यथाहारं वैमृते स्वाहा चरम् एवं मां ब्रह्मयन्तु सर्वतः स्वाहा प्रतिवेशोऽसि प्रमाभाहि प्रमापद्य स्वाहा एतास्तिस्रो व्याहृतयः तासामहस्मेतां चतुर्थीं माहाचमस्य प्रवेदयते मह इति अन्यन्यान् देवताः भूरिदेवा अयल्लोकः भुव इत्यन्तरिक्षं स्वरित्यसौ लोकः मह इत्यादित्यः आदित्येन वाव सर्वे लोकाग्निः भुव इति वा इति सामानि स्वरिति यजोगुंषि मह इति ब्रह्म ब्रह्मणा वाव सर्वे वेदा महीयन्ते भूरिति वै प्राणः भुव इत्यपानः स्वरिति व्यानः मह इत्यन्नम् अन्नेन वाव सर्वे प्राणा महीयन्ते तावा एताश्चतुस्रश्चतुर्था सर्वेऽस्मै देवा बलिमावहन्ति स य एषोत्तरहृदय आकाशः तस्मिन्नयं पुरुषो मनोमयः अमृते य एषस्तमैवावलम्बते सेन्द्रयोनिः यत्प्रासोके शान्तोऽभिमर्दते यवो ह्यशीर्षकपाले भूरित्यग्नौ प्रतिष्ठति भव इति वायो स्वरित्यादित्ये मह इति ब्रह्मणि आप्नोति स्वाच्यम् आप्नोति मनसस्परिम् प्राणारामं मनानन्दं शान्तिसमृद्धमृतम् इति प्राचीनयोग्योपास्म पृथिव्यन्तरिक्षं चतुर्दिशो वान्तरदिशाः प्राणो ज्ञानो पान उदानः चक्षुश्रोत्रं मनोवाक्पत् चर्ममागं संकृष्णावास्थिमज्जा एतदधिविधाय ऋषिरपोषत् तां सर्वा इदगं सनगं पान्तेनैव पान्तस्पृणोतीति ओमिति ब्रह्म ओमितीदगं सर्वम् ओमित्येतदग्रहस्नवा श्रावयन्ति ओमिति सामानि गायन्ति ओं सोमिति शस्त्राणि शंसन्ति
ओमित्यर्थर्यप्रहरं प्रतिगृह्णाति ओमित्य ब्रह्मा आप्नमानीते ब्रह्मैवोपाप्नोति ततञ्च स्वाध्याय प्रवचने च सत्यञ्च स्वाध्याय प्रवचने च तमश्च स्वाध्याय प्रवचने च तमश्च स्वाध्याय प्रवचने च अधिकनश्च स्वाध्याय प्रवचने च आनुषञ्च स्वाध्याय प्रजास्वाध्याय प्रवचने च प्रजनश्च स्वाध्याय प्रवचने च प्रजातिश्च स्वाध्याय प्रवचने च सत्यमिति सत्यवचाराधीकरः तमैति तपो नित्यपौरुषिष्टिः स्वाध्याय प्रवचने एवेति नाको मूर्धवक्षसं सुमेधामृतोक्षितः इति त्रिशङ्को वेदानुवचनम् वेदमनोच्याचार्योऽन्ते वासिनमनशास्ति सत्यं वद धर्मं चर स्वाध्यायान् आचार्याय प्रियन्तं मागच्छेत्सि सत्यान्न प्रमदितव्यं धर्मान्न प्रमदितव्यं कुशलान्न प्रमदितव्यं भोज्येन प्रमदितव्यं स्वाध्याय प्रवचनाभ्यान्न प्रमदितव्यं देवविदगान्यनवध्यानि कर्माणि तानि सेवितव्यानि नो इतराणि यान्यस्माकं सुचरितानि तानि त्रयोपास्यानि नो इतराणि एके चारुमच्छेयांसो ब्राह्मणाः तेषां प्रयासनेन प्रश्वसितव्यं श्रद्धया देयम् अश्रद्धया देयं श्रिया देयं ह्रिया देयं धिया एतत्तद्ब्राह्मणाः सम्मर्षिणः युक्ता आयुक्ताः अलोक्षा धर्मकामाः स्युः यथा ते तत्र वर्तेरन् तथा तत्र वर्तेथाः थाभ्याख्यातेषु एतत्र ब्राह्मणाः समोक्षा धर्मकामाः स्युः यथा ते तेषु वर्तेरन् तथा तेषु वर्तेथाः एष आदेशः एष उपदेशः एष वेदोपनिषत् एतदनुशासनम् एवमुपासितव्यम् एवमुपैचिदुपास्यम् क्रमः नमो ब्रह्मणे नमस्ते वायो तमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्मावादिशं ऋतमवादिशं सत्यमवादिशं तन्मामावीत तद्वक्तारमावीत आवीन्मां यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो तमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ऋतं वदिष्यामि तद्वक्तारमयो अवतु माम् अवतु वक्तारम् ॐ शान्तिः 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 ॐ अहं रुद्रे सर्वसुभिश्चरादित्येन विश्वदेवै पापिधर्म्यहमिन्द्रं धर्म्यहं पुष्पामृतभूषणं भगम् अहं तथा मित्रविनं हविष्पदे सुप्राप्ये एतमानाय सुन्वदे अहं राष्ट्री सङ्गमनीयसूनां चिकीर्षे प्रथम यज्ञियानां अमन्त गोमान्त उपक्षीयन्ते श्रुतिश्रुतश्रद्ध्यवन्ते वदामि अहमेव स्वयमिदं वदामजुष्टं देवेभिरुदम अन्तः समुद्रे ततो वितिष्ठे भुवनानपि श्रोतामून्यान् वर्ष्मनोपस्पृशामि अहमेव त्वदैव प्रवां व्यारभमाना भुवनानि विश्वा हरो देवा पर एना पृथिव्यै तावती महिमा सम्बभूवा ॐ शान्तिः सिंहन्तुलिता यज्ञिः तामग्निवर्णान् तमसात्वलन्तीं वैरोधनीं कर्मफले दुष्टा दुर्गां देवीं शरणमहं प्रपद्ये अग्ने त्वं पारयामभ्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा ओयोः विश्वानि नो दुर्गः जातवेदस्य त्वं न नाभादुलितादिवर्षेणोऽस्माकं बोध्वनिता तनूनां रतनाचितकं सह सनः परशतति दुर्गाणि विश्वाक्षामद्देवोऽस्मादिदुरितात्यग्निः
ఇది కింద సాయంత్రం ఎందుకండి సరేనా డబ్బులు మాత్రం చితివి సాధకుడైన సాంకృతికి అష్టాంగ యోగం బోధించి యోగుల పాలిట దైవమువై యోగిరాజువై నిలచితివి బ్రహ్మదేవుని తలపులను అక్షర పరబ్రహ్మను దళాధనుడు నిన్ను స్మరింప ప్రత్యక్షం వై నిలచి అష్ట సిద్ధుల నిశ్చితివి అమిత పరాక్రము చేసితివి అశాంతి నొందిన రేణితివి కరుణానందు కరుణిందు ఆనంద వైకుంఠధామం సచ్చిదానందం శ్రీపాదరాజం శరణం ప్రపద్యే శ్రితపారిజాతం శరణం ప్రపద్యే శ్రీపాదరాజం శరణం ప్రపద్యే శ్రితపారిజాతం శరణం ప్రపద్యే వేదాంత వేద్యం వరయోగి రూపం జగత్ ప్రకాశం సురలో తెలుపు నలుపుల తలపుల మాయ మాయను బాపు ముదతాత్రేయ మాయను బాపు ముదతాత్రేయ అనుదినము పఠింతునయ శ్రీ గురు చరితము పారాయణగా అనుదినము పఠింతునయ తెలిసి తెలియక చేసిన కర్మలు శుభకర్మలుగా మార్చుమయ తెలిసి తెలియక చేసిన కర్మలు శుభకర్మలుగా మార్చుమయ తెలుపు నలుపుల తలపుల మాయ మాయను బాపు ముదతాత్రేయ తెలుపు నలుపుల తలపుల తొలగించుమయ్యా గురువు దైవము నీవేనయ్యా
करोमि अमृतोपमस्तु अमृतोपस्करणमसि ओम प्राणाय स्वाहा ओम अपानाय स्वाहा ओम व्यानाय स्वाहा श्री वल्लभ गुरुवर सरस्वती तव शरणं श्रीपाद श्री वल्लभ तव शरणं तव शरणं श्री गुरुनाथ तव शरणं